गवेषयन् जगत्रयेषु वेदमातरं चिदात्मनाकृतस्थितं समत्र चाज्यलब्धवान् बुदस्तृगदमहोदया प्रणौ विभक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्णवम् सुखीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाजसं जनौ न वापि हीयते तवेश भवाद्यदक्कुपुत्रता न भासते नमामि मुक्तविद्रुमप्रतप्तहाटकासित वदात वन्नसुन्दरैषडर्दलोललोचनैः सरोजशम्बबान्धवप्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्दसम्मितैः विराजमानविग्रहं सुरेशापसप्रभां समस्तदेववन्दिता वराभयाङ्कुशान्वितैः कपालशूलशङ्खचक्रसारसद्वयी गुणाङ्कितैकरैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डलप्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयिनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनं शुचीन्दुसूर्यविग्रहं शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभां पदद्वयानुकम्पितत्स्वशक्तिचक्रसेवितां परेशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणि बभूवयामहे सितुः विपत्रितादिभेदतोलताय मानविग्रहत्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुकारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासिभक्तिसम्भवम् स्वभक्तहं ससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवा न वेति स्मरादि स्मरादिदिग्धमानसं षडूर्विनित्य पीडितं जनं दिधीर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूषरे सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसू स्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः निलिम्पनिं न गामिषेण पाददौ जं जलौ यदीयमागतं कीर्तितनोतु न सिवन्तु सा स्वदं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसे यदि कथं स्वपादिचिन्तनोद्वैभवं महीश्वरि यतोद्गृचिन्तकं दयातृसेक्षसेन माजसम् अनेकदोषदूषिते स्वनिर्विवेचनासति स्वतन्त्रशक्तिरीश्वरी भवाधनाशकारिणि कृपामयीन्दृशं विधाय सा स्वभक्तिपात्रितं स्वपत्कजे मधुव्रतं करोतु मामहर्निशम् त्रिसन्ध्यमिष्टदैवतं सुकेशवास्यजंस्तवं स्मरन् हृदि दभावनो विधाय वेदमातरौ विधूय पापसञ्चयौ वितीर्यकीर्तिमुत्तमां इह त्वमुत्र कैवलं पदं स निर्भयम् सदा जगत्रयेषु वेदमातरं। वेदमातरं चिदात्मनाकृतस्थितं समत्र चाजलब्धवान् उदस्तृगदमहोदया प्रणौमि भक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्नवम् सुखीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाजसं जनौ न वापि हीयते तवेश दिशिपालने ननु भवाद्यदक्कुपुत्रता न भासते प्रसुहृदि नमामि मुक्तविद्रुमप्रतप्तहाटकासित वदातवन्नसुन्दरैषडर्दलोलोचनैः सरोजशम्बबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्दसम्मितैः विराजमानविग्रहं सुरेशापसप्रभं समस्तदेववन्दिता वराभयाङ्कुशान्वितैः कपालशूलशङ्खचक्रसारसद्वयी गुणाङ्कितैः करैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डलप्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयिनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनं शुचीन्दुसूर्यविग्रहं शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभां पदद्वयानुकम्पितत्स्वशक्तिचक्रसेवितां परेशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणि बभूवयामहे सितुः विपत्तितादिभेदतोलताय मानविग्रहत्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुकारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासिभक्तिसम्भवम् स्वभक्तहं ससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवा न वेति दुःसह स्मरादिदिग्धमानसं षडूर्विनित्य पीडितं जनं दिदीर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूषरे सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसू स्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः <tell> निलिम्पनिं न पाददौ यदीयमागतं कीर्तितनोतु न शिवन्तु सा स्वदं भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्खसे यदि कथं स्वपादिचिन्तनोऽध वैभवं न हीश्वरि यतोद्वृचिन्तकं माजसम् अनेकदोषदूषिते स्वनिर्विवेच नासति स्वतन्त्रशक्तिरीश्वरी भवाधनाशकारिणि कृपामयीं दृशं विधाय सा स्वभक्तिपात्रितं स्वपत्कजे मधुव्रतं करोतु मामहर्निशम् सुकेशवास्यजं सुकेशवास्यजंस्तवं स्मरं हृदि दभावनो विधाय वेदमातरौ विधूय पापसञ्चयं वितीर्यकीर्तिमुत्तमां इह त्वमुत्र कैवलं पदं सयाति निर्भयम् सदा जगत्रयेषु वेदमातरं चिदात्मनाकृतस्थितं समत्र चाज्यलब्धवान् उदस्तृगदमहोदया प्रणौमि भक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्नवम् सुखीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाजशं नवापिहियते न वापि हीयते तवेश भवाद्यदक्कुपुत्रता न भासते नमामि मुक्तविद्रुमप्रतप्तहाटकासितवदातवन्नसुन्दरैषडर्दलोललोचनैः सरोजशम्बबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्दसम्मितैः विराजमानविग्रहं सुरेशापसप्रभां समस्तदेववन्दिता पराभयाङ्कुशान्वितैः कपालशूलशङ्खचक्रसारसद्वयी गुणाङ्कितैः करैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डलप्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयिनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनं शुचीन्दुसूर्यविग्रहं शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभाम् पदद्वयानुकम्पितत्स्वशक्तिचक्रसेवितां परेशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणि बभूवयामहेसितुः विपत्तितादिभेदतोलताय मानविग्रहत्रयीश्वरी सदा तु सा जगजयाय जायताम् नमामि तन्मुकारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासिभक्तिसम्भवम् स्वभक्तहंसेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् वेति वेत्ति दुःसह दिग्धमानसं षडूर्विनित्य पीडितं जनं दिदीर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूषरे सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसु स्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः निलिम्पनिं न गामिषेण पाददौ जं जलौ यदीयमागतं कीर्तितनोतु न सा स्वदं भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसे यदि कथं स्वपादिचिन्तनोऽध वैभवं न हीश्वरि यतोद्वृचिन्तकं दयातृशेक्षसेन माजसम् अनेक दोष दूषिते स्वनिर्विवेचना सती स्वतंत्रशक्तिश्वरी भवाधनाशकारिणी कृपायी दृशम विधाय सा स्वभक्ति पात्रित स्वत्क मधुव्रत करोश त्रिसंज्ञमिष्टदैवतं सुकेशवास्यजंस्तवं स्मरन् हृदि दभावनो विधाय वेदमातरौ विधूय पापसञ्चयं वितीर्यकीर्तिमुत्तमां इह त्वमुत्र कैवलं पदं सयाति निर्भयम् सदा जगत्रयेषु वेदमातरं चिदात्मनाकृतस्थितं समत्र चाजलब्धवान् उदस्तृगदमहोदया प्रणौ विभक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्नवम् सुखीनलोकपातिनि सतां कृपाति शोभते ह्यसुधां सुचक्षुषे क्षयाम्बमाजनौ न वापि हीयते तवेश दिशिपालने ननु भवाद्यदक्कुपुत्रता न भासते नमामि मुक्तविद्रुमप्रतप्तहाटकासितवदातवन्नसुन्दरैषडर्दलोलोचनैः सरोजशम्बबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्दसम्मितैः विराजमानविग्रहं सुरेशचापसप्रभां समस्तदेववन्दितां वराभयाङ्कुशान्वितैः कपालशूलशङ्खचक्रसारसद्वयी गुणाङ्कितैः करैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् प्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयिनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनं शुचीन्दुसूर्यविग्रहं शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभाम् पदद्वयानुकम्पितत्स्वशक्तिचक्रसेवितां परेशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणि बभूवयामहे सितुः विपत्तादिभेदतोलताय मानविग्रहत्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुकारविन्दपञ्चकं मलापहं गलैकनालकं सदा स्वभक्तहं ससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवान्न वेत्ति दुःसह दिग्धमानसं षडूर्विनित्य पीडितं जनं दिदीर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूषरे सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसु स्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः <laughs> निलिम्पनिं न पाददौ च जञ्जलौ यदीयमागतं कीर्तितनोतु न शिवन्तु सा स्वदं भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसे यदि कथं स्वपादिचिन्तनोद्ध वैभवं महीश्वरि यतोद्वृचिन्तकं दयातृसेक्षसेन माजसम् अनेक दोष दूषिते स्वनिर्विवेचना सती स्वतंत्रशक्तिश्वरी भवाधनाशकारिणी कृपायी दृशम विधाय सा स्वभक्ति पात्रि मधुव्रतम करोतु करोश त्रिसंयमिष्टदैवतं सुकेशवास्यजंस्तवं स्मरन् हृदि दभावनो विधाय वेदमातरौ विधूय पापसञ्चयं वितीर्यकीर्तिमुत्तमां इह त्वमुत्र कैवलं पदं स याति निर्भयम् इति श्रीमहागायत्री लीलास्तुति सम्पू No.